सूर्या सर्वदुःखहर्ता च भवेद् रोगभयापः। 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 सूर्या सर्वदुःखहर्ता च भवेद् रोगभयापः।
सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः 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 सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः
सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः
सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः
सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः सूर्यः सर्वदुःखहर्ता च भवेद् रोगभयापहः
सूर्यः सर्वदुःखहर्ता च भवेद्रोगभयापहः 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 सूर्यः सर्वदुःखहर्ता च भवेद्रोगभयापहः
सूर्या सर्वदुःखहर्ता च भवेद् रोगभयापहः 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 सूर्या सर्वदुःखहर्ता च भवेद् रोगभयापहः।